हरि ओम्, हरि ओम्। गणेशाय नमः। गजानन गणपति भगवान की जय। अम्बे माता की जय। श्री सत्यनारायण भगवान की जय। ओम गणनाथ सरस्वती रवि शुक्रो बृहस्पति पंचेतास्मरे नित्यं वैदवाणीं प्रवर्तते। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। अधिक मास, आषाढ़ मास, पुरुषोत्तम मास के उपलक्ष्य में भगवान सत्यनारायण भगवान की पूजा और कथा प्रारंभ करेंगे, पूजन प्रारंभ करेंगे अनीता देवी सेन जी के नाम से। श्री गणेशाय नमः। ओम पवित्रः पवित्रो आधर्वास्तांगतोऽप्यस्मत्पुण्डरीकाचं स भय्याभेन्द्र प्रियात्मनियम केशवाय नमः स्वाहा। नारायणाय नमः स्वाहा। माधवाय नमः स्वाहा। गोविन्दिति हस्तप्रक्षाल्यं महापृथिवीति मन्त्रस्य मेरु पृष्ठे तिलतलं चन्द्रकुर्मो देवतासन्वृतकर्णे विनियोगः पृथ्वीतार्धालोकादेयुक्तं कृष्णादादुं धारे मां देवी पवित्रं कुरु चासनम्। यजमान लाटे स्वस्ति तिलकं स्वस्ति इन्दुवृद्धद्रवाः स्वस्ति न भूभैस्वेदाः स्वस्ति नस्तार्क्ष्योऽरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। हस्ते गन्धापुष्पाणिं चादाय भद्रुक्तं मणिजुः हरिः ओं मानोद्राग्रतभोजन्ति स्वतो दधासो अवधीदासुद्विदः देवानो जता सजुद्रे असन्नतायोर्चितारो दिवे दिवे देवानां भद्रासुमतिरिजु यतां देवानां रातिर्भिनो निवर्ततां देवानां सुखमुपसेतमावयं देवानायुः प्रतिरन्तु जीवसेदान् पूर्वयानि विराहुमहे वयं भगमित्रमतिथिं दक्षमस्थितं मार्जमणं वरुणकुं सोमसना सरस्वतीनः शुभकामये दुरतः तन्नो वातोमयो भुवातु वेदन्तर्माता पृथिवी तदाजुः सद्रावाणः सोमसुतोमयो भुवति त्रिणुदन्त्रिण्याजुवं माधमीलानं जागथास्तासोदन्दियन्दिमसे होमये वयं मामुखानो यदा वेदसामसुते रचिता पायुजतः स्वस्तये स्वस्ति न इन्द्रो प्रत्यद्रवाः स्वस्तिनः पूषाय सुवेदाः स्वस्ति नस्तार्क्ष्योऽरिष्टनेमिः स्वस्ति नो बृहस्पतिर्धातुपतिर्बृहस्पतिमामृतः प्रतिमातरः सुवञ्जावानं जगदेवजग्मयः अग्निजुभामनवः सूरजचतुर्नो देवाभराय मन्यवदं कर्णेभिः शृणुयामदेवाभदं भजेमाक्षवीर्चित्राः श्रीरङ्गतिष्ठुवाघुंसस्वनो विरुदेवैतन्दितायुधसन्धिवृतवन्ति देवाचित्रांसरात्रसन्तनुनाम रुद्रासोजितपितरौ मधियारीति गतायुर्यन्तोः आदित्यदेवरदित्यदन्तरिक्षमन्त्रमाता सविता समुद्रः द्वे देवा अदितिः पञ्चजनादितिर्जातमदितिर्जनित्वं महदेवः शान्तरन्तरिकं शान्तिपृथिवी शान्तरापशान्तिरोगदेह शान्तिः वनस्पतयः शान्तिस्वे देवाः शान्ति ब्रह्म शान्तिरुगुं शान्ति शान्तिरो शान्ति क्षामा शान्तिरेति यतो यतमेयते भयं गुरुसन्ध्यः भयन्नपशुभ्यः सुशान्तिर्भवतु सर्वर्षशान्तिर्भवतु सकलभद्रादि शान्तिर्भवतु। देवता नमस्कारम। अब सभी देवी देवताओं को नमस्कार करेंगे अनिता देवी से। श्रीमन महागणाधिपति नमः। श्री लक्ष्मी नारायणाभ्यां नमः। श्री उमा महेश्वराभ्यां नमः। श्री सचिवरंद्राभ्यां नमः। श्री देवताभ्यो नमः। श्री कुल देवताभ्यो नमः। श्री ग्राम देवताभ्यो नमः। श्री स्थान देवताभ्यो नमः। श्री सर्वेभ्यो देवेभ्यो नमः। श्री सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिबुद्धि सहिताय श्रीमन महागणाधिपति नमः। सांगाय च परिवाराय सायुधाय ससद्धिकाय च वाहनाय च भूषणाय भगवते एतत् कर्मप्रधान देवताभ्यो नमो नमः। श्री कृष्ण देवताभ्यो नमो नमः। श्रीमान मुकुंदाय नमो नमः। प्रार्थना पूर्वक करोमि। नमस्कारं अहं सुमुखस्य तदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो युग्मनाथो विनायकः धूम्रकेतुरगणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि अपरे शृणुयाद्भिः। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटस्यैव विघ्नस्य न जायते। शुक्लां भरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये सर्वविघ्नोपशान्ते। अभिषितार्चित्यर्थं पूजितो यसुरासुरै सर्वविघ्नहरन्तसमयगणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति सानमङ्गलं येषां हृदयस्थो भगवान् मङ्गलायस्तनो हरिरावस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषां दृक्सामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र भूतिर् ध्रुवाणि तिरमतिर्ममः सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरः सरस्वती प्रणम्यादौ सर्वकार्यार्थु सिद्धये। प्रार्थना पूर्वक नमस्करोमि। नमस्कारं। अब अनिता देवी सेन जी के नाम से महासंकल्प करेंगे पूजन का। ओम विष्णवे नमः। ओम विष्णवे नमः। ओम विष्णवे नमः। विष्णु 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 श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञा प्रवर्तमान साध्य श्री ब्रह्मणो नित्य प्रार्थे तदेतवाराकल्पे वैवस्वतमन्मन्त्रे अष्टाविंशतिमे कलियुगे किलप्रथम चरणे जम्मूद्वीपे भरतवर्षे भारतखण्डे खरगोणमण्डलान्तर्गत संभागे श्री नवग्रह मंदिर क्षेत्रे कुन्दा नदी समीपे कीलक नाम संवत्सरे अमुकायनकुमासे अधिक आषाढ़ मासे पुरुषोत्तम मासे बृहस्पतिवासराणितायां नक्षत्रे पूर्वा फाल्गुनी दोष नक्षत्रान्वितायां देवराजगुरुः कर्करास्ति देवराजगुरुः शेषेषु ग्रहेषु यथायथं तत्स्वयं ग्रहगुणगणविशेषमिष्टायां महशुभमुनितौः यजमानां गोत्रत्वं आपका नाम और आपका गोत्र बोलिए। अनिता देवी सेन नाम्नोऽहं मह गोत्रत्वन्नोऽहं मह मम आत्मनः सुहृते स्मृति प्राणोक्तवेदुक्तफलप्राप्त्यर्थं ऐश्वर्याभिवृद्ध्यर्थं प्राप्तलक्ष्मी प्राप्त्यर्थं प्राप्तलक्ष्म्याः चिरकाल संरक्षणार्थं सकलमनिश्चितकामना संसिद्ध्यर्थं लोके सभायां राजद्वारे वा सर्वत्रेषु विजयलाभादि फलप्राप्त्यर्थं ऐश्वर्याभिवृद्ध्यर्थं प्राप्तलक्ष्मी प्राप्त्यर्थं प्राप्तलक्ष्म्याश्चिरकाल संरक्षणार्थं सकलमनिश्चितकामना संसिद्ध्यर्थं लोके सभायां राजद्वारे वा सर्वत्रेषु विजयलाभादि फल प्राप्त्यर्थं जन्मकुण्डल्यां मृतकुण्डल्यां चन्द्रकुण्डल्यां सुग्रह स्थित सुग्रह निवारणार्थं सकलमनिश्चितकामना संसिद्ध्यर्थं अनिता देवी सेन नाम्नोऽहं भगवते राजराजेश्वर ओंकारेश्वर महाकालेश्वर विष्णु देवता सहितः महाकाली महालक्ष्मी महासरस्वती सहित नवग्रह देवताभ्यो नमो नमः। आदित्यादि नवग्रह देवताभ्यो नमो नमः। कृपा प्रसाद फल प्राप्त्यर्थं श्री सत्यनारायण देवता आशीर्वाद प्रसाद फल प्राप्त्यर्थं आदित्यादि नवग्रह कुलता प्रसन्नता सिद्ध्यर्थं महेन्द्रादि दशदिक्पाल प्रसन्नता सिद्ध्यर्थं आदिदेविकादि भौतिकाध्यात्मिक त्रिविधतापोपशमनार्थं धर्मार्थकाम मोक्ष चतुर्विध फल प्राप्त्यर्थं अद्य दिवसे अधिकमासे उपलक्ष्ये सत्यनारायण देवताः कृपा फल प्राप्त्यर्थं सत्यनारायण देवताः श्रीमन्महागणाधिपतये नमो नमः। गणपति देवताः बालमुकुंद देवताः पुण्यावाचन देवताः वरुण देवताः षोडशमातृका दिव्ये नवग्रह देवता सहित सत्यनारायण कथा पारायणः अद्य दिवसमहं करिष्ये। ओम जाग्रतो दूरमुदयति देवन्ता सुप्ता तथैवैति दूरङ्गमञ्ज्योतिषां ज्योतिरेकन्तनिमे मनः शिवसङ्कल्पमस्तु सिद्धिसङ्कल्पमस्तु। अनिता देवी सेन जी संकल्प पूर्ण हुआ। गौरवत्वः दीपस देवताभ्यो नमो नमः। दीपक भगवान का पूजन करेंगे। ओम अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निर्ज्यो ज्योतिर्जः स्वाहा सूर्यो ज्योतिर्जः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। दीपस्य देवताभ्यो नमो नमः। गन्धाचोदवाणीं समर्पयामि। प्रार्थनापूर्वकं नमस्करोमि। नमस्कारं। शुभं करोति कल्याणम् आरोग्यं सुखसम्पदाम् शत्रुबुद्धि विनाशाय दीपज्योति नमोस्तुते। मध्याह्न दीप नमोस्तुते। प्रार्थनापूर्वकं नमस्करोमि। नमस्कारं। अतः गुरु ध्यानम, अपने गुरु जी का ध्यान करेंगे। ओम अखंड मंडलाकारं व्याप्तं येन चराचरं तदपदं दर्शितं येन तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। गुरुदेवताभ्यो नमो नमः। चरणकमलेभ्यो नमो नमः। ये गन्धादिः सम्पूज्य प्रार्थनापूर्वकं नमस्करोमि। नमस्कारं। ज्ञानमूलं गुरुर्मूर्ति मंत्रमूलं गुरु कृपा चरणमूलं गुरुर्वाक्य मोक्षमूलं गुरु कृपा। गुरुदेवता।